हरि ओम् नमः सर्वेभ्यः। अद्य त्रयोविंशतितमे कक्षार्थं सर्वेभ्यः स्वागतम्। Welcome you all for the 23rd session on online Sanskrit classes. गतकक्षायाः पुनस्मरणं कृत्वा वयम् अग्रे चरामः। अत्र गतकक्षायां वयं व्याकरणविषयं दृष्टवन्तः। उदाहरणम् अनुस्वारस्य विषयः, अनन्तरं णत्वस्य विषयः। उदाहरणम् अनुस्वारः इत्युक्ते the dot above the any character, that is called as anuswara. So अनुस्वारः कुत्र प्रयोक्तव्यः इत्यस्मिन् विषये वयं दृष्टवन्तः। पृथक् वीडियो अपि आसीत्। अनन्तरं णत्वं उदाहरणं नकारः, मूर्धन्यनकारः, अनन्तरं तालव्यनकारः, कुत्र तेषां तयोः प्रयोगः कुत्र भवति इत्यपि वयं दृष्टवन्तः। यदा कदापि निमित्तं भवति तत्र मूर्धन्यनकारः भवति, यदा निमित्तं न भवति तर्हि तालव्यनकारः भवति इति वयं दृष्टवन्तः। अत्र निमित्तम् इत्युक्ते रेफः, षकारः, रकारः, एते त्रयः वर्णाः णत्वस्य निमित्तं भवति। अनन्तरम् अनुस्वारः अत्र यदा अग्रिमपदस्य आरम्भे स्वरः भवति चेत् मकारः भवति अथवा अनुस्वारः भवति। उदाहरणं यदि अग्रिमपदस्य आरम्भे कान्सोनेण्ट् व्यञ्जनं यदि भवति तर्हि मकारस्य अनुस्वारः भवति, अथवा मकारस्य अनुस्वारः न भवति, मकारः एवमेव तिष्ठति इति वयं दृष्टवन्तः। अनन्तरं चित् चन एतयोः प्रयोगः अपि कुत्र कथं करणीयः इत्यपि वयं दृष्टवन्तः। उदाहरणमस्ति कश्चित्, अनन्तरं कश्चन। सो सामान्यतया चित् चन एतौ शब्दौ सामान्यतया प्रश्नपदेन सह एव भवति। यदि किमपि प्रश्नपदं भवेत् तस्मात् अनन्तरं चित् चन योजनं भवति। चित् चन योजनेन कः अर्थः भवति इत्युक्ते वयं स्पष्टतया न जानीमः, परन्तु अस्ति इति वयं जानीमः। तस्मिन् समये चित् चन प्रयोगः कर्तुं शक्यते। उदाहरणं कश्चित्, अत्र कश्चित् इति पदं कः प्लस् चित् इति कश्चित् इति भवति। अत्र कश्चित् इत्युक्ते कश्चित् बालकः। उदाहरणं कश्चित् बालकः इत्युक्ते बालकः अस्ति इति वयं जानीमः, परन्तु तस्य विवरणं वयं न जानीमः। परन्तु बालकः अस्ति जानीमः, परन्तु सः कः, तस्य नाम किं, सः कुत्र वसति, तादृश अन्यविवरणं तस्य विषये वयं न जानीमः। तस्मिन् समये कश्चित् इति प्रयोक्तुं शक्नुमः। उदाहरणं कश्चित् बालकः मार्गे गच्छति, अनन्तरं कश्चित् पुरुषः आगच्छति, एवं भवति। अत्र कश्चित् कश्चन द्वयोः भेदः कोऽपि नास्ति। सो सामान्यतया सर्वदा चित् चनयोः चनयोः भेदः कोऽपि नास्ति, परन्तु कश्चित् भेदः कुत्रचित् दृश्यते, परन्तु अत्र वयं तस्मिन् विषये वयं चर्चां न कुर्मः। इदानीम् अस्माकं दृष्ट्या चित् चन द्वयोः अर्थः तु समानः इति वयं चिन्तयामः। अत्र कश्चित् काश्चित्, अत्र कः प्लस् चित् कश्चित्, कः प्लस् चन कश्चन। अनन्तरं काचित्, का प्लस् चित् काचित्, का प्लस् चन काचन। अत्र कश्चित् इति पुल्लिङ्गशब्दः, काचित् इति स्त्रीलिङ्गशब्दः। अनन्तरं तथैव किम् इति सकलिङ्गशब्दः अस्ति। तत्र किं प्लस् चित् किञ्चित्, किं प्लस् चन किञ्चन, एवं भवति। अत्र काचित् महिला, काचित् वाटिका, काचित् उत्पीठिका, एवं भवति प्रयोगः। तथैव किञ्चित् जलं, किञ्चित् मित्रम् आगच्छति, किञ्चित् वस्त्रं, किञ्चित् द्वारं, किञ्चित् गृहम्, एवं तेषां प्रयोगः भवति। अनन्तरम् अग्रिमविषयः वाट्साप् मध्ये यदा मया सन्देशं प्रेषितं तदा अनेकजनैः एतादृशदोषः कृतः। उदाहरणं कश्चित्, काचित्, किञ्चित्
एते त्रयः शब्दाः अपि एकवचनशब्दाः, अनन्तरं तेषां लिङ्गभेदः अपि अस्ति। कश्चित् इति पुल्लिङ्गम्, अनन्तरं काचित् इति स्त्रीलिङ्गं, किञ्चित् इति नपुंसकलिङ्गम्, एवं भवन्ति। तथैव एते त्रयः शब्दाः अपि, एतानि त्रीणि पदानि अपि प्रथमाविभक्तिरूपाणि। कश्चित् पुरुषः आगच्छति, अत्र पुरुषः प्रथमा विभक्ति भवति। यदा प्रथमा विभक्तिशब्दः कोऽपि अस्ति चेत् तेन सह कश्चित् इति प्रयोक्तुं शक्नुमः। अतः त्रयः विषयाः ज्ञातव्याः सन्ति। प्रथमः तस्य वचनं, लिङ्गम्, अनन्तरं विभक्तिरूपम्। एतान् त्रीन् वयं दृष्ट्वा वयम् एतेषां प्रयोगं वयं कुर्मः। अनन्तरं यथा मया पूर्वमेव उक्तं, चिच्चन सामान्यतया प्रश्नपदेन एव सह भवति। अतः कदा इति प्रश्नपदम् अस्ति, तेन सह अपि प्रयोक्तुं शक्नुमः। कदाचित्, कदाचन। अत्र इत्यस्य अर्थः किं भवति? कदाचित् इत्युक्ते सर्वदा इति न। सर्वदा कदाचित् वृष्टिः भवति इत्युक्ते सर्वदा वृष्टिः न भवति, कदाचित् वृष्टिः भवति इत्येव तस्य अर्थः भवति। कदाचित्, सम्टैम्स्। अनन्तरं कुत्रचित् मम पुस्तकम् अस्ति। मम पुस्तकम् अस्ति इति अहं जानामि, परन्तु कुत्र अस्ति इति न जानामि। कुत्रचित्, somewhere it is there। अतः चिच्चन सामान्यतया आङ्ग्लभाषया वक्तव्यं चेत् चिच्चन सम् इत्यस्मिन् अर्थे एव भवति। उदाहरणं कश्चित्, someone, काचित्, someone, किञ्चित्, something। So here कश्चित्, काचित्, based on the gender it varies, and kadachit sometimes, kutrachit somewhere। अनन्तरम् अन्यः विषयः अपि आसीत् गतकक्ष्यायां। यथा चिच्चन प्रश्नपदेन भवति, तथैव अपि इति शब्दः अपि प्रश्नपदेन एव भवति। अत्र कोऽपि, कापि, किमपि, वयं त्रीणि प्रश्नपदानि वयं स्वीकुर्मः। कः, का, किं। कः प्लस् अपि कोऽपि, का प्लस् अपि कापि, किं प्लस् अपि किमपि। तर्हि अपि इत्यनेन योजनेन किं भवति, तस्य अर्थः कः भवति इत्युक्ते, कोऽपि इत्युक्ते एनी, आङ्ग्लभाषया वक्तव्यं चेत् कोऽपि, एनीवन्, कापि, एनीवन्, किमपि, एनिथिङ्ग्, एवं तेषाम् अर्थः भवति। कोऽपि अस्ति वा, कोऽपि श्लोकं वदति वा, सो केन् एनीवन् टेल् श्लोका। कापि महिला गीतं गायति। अनन्तरं किमपि पुस्तकं ददातु, गिव् मी एनी बुक्। सो तादृशप्रयोगः अत्र भवति। अत्रापि कोऽपि, कापि, किमपि। अत्रापि यथा कश्चित्, काचित्, किञ्चित्, तत्र लिङ्गभेदः, वचनभेदः, विभक्तिभेदः आसीत्, तथैव अत्रापि लिङ्गभेदः, वचनभेदः, विभक्तिभेदः भवति। कोऽपि इति पुल्लिङ्गशब्दः, कापि इति स्त्रीलिङ्गशब्दः, किमपि इति नपुंसकलिङ्गशब्दः। परन्तु एते त्रयः शब्दाः अपि प्रथमाविभक्तिरूपाणि, अनन्तरम् एकवचनरूपाणि। तद्वयं स्मरामः। तद् उचितस्थाने वयम् एतेषां प्रयोगं वयं कुर्मः। अत्र एतेषु विषयेषु कोऽपि सन्देहः अस्ति चेत् प्रष्टुं शक्नुवन्ति। So if you have any questions on these topics, you can ask now. अस्तु, अद्यतनविषयः अस्ति तव्यत् अनीयर् इति। अत्र तव्यत् अनीयर् एतयोः अर्थः कः? So what is the meaning of this? These are not words. These are called as pratyayas. They are nothing but suffixes, what we call in English. So when we add these suffixes to certain verbs, they give some meaning. So tavyat and aniyar, they are not words. They are the suffixes attached to the verb roots
which gives some meaning. So what is the meaning which it gives? It gives the meaning of should be done, or must be done, or needs to be done, or any of that sort. So we want to say the work has to be done. I need to do the work. I have to go to temple, or I have to sleep. I have to play. So when you have to say I have to, I must, I should. So in these cases you can use tavyet and aniyar. So katham एतयोः प्रयोगः कथं भवति इति वयं पश्यामः. उदाहरणं करोति इति शब्दः अस्ति. वयं जानीमः बालकः करोति. बालकः पाठं बालकः उदाहरणं माता पाकं करोति. बालकः भोजनं करोति. एवं वयं प्रयोगं कृतवन्तः. अत्र करोति इत्यस्य प्रयोगः स्पष्टः अस्ति. तस्य तव्यत् अनीयर् रूपे एवं भवितः. उदाहरणं करोति कर्तव्यं करणीयम् एवं भवति. कर्तव्यं करणीयं. सो कर्तव्यं मस्ट बी डन, करणीयं मस्ट बी डन. सो अत्र अर्थभेदः कोऽपि नास्ति. देयर इज नो डिफरेंस इन द मीनिंग, but there is a little difference you can observe between tavyat and aniyar. Tavyat generally stresses the action and aniyar doesn't stress the action, but for beginners you can assume both are equal. So karoti, the tavyat aniyar rupams will be kartavyam karaniyam. And anantaram gacchati, balakah devalayam gacchati. So that is how we use gacchati form. The tavyat and aniyar forms are gantavyam gamaniyam. It means as to be, must be gone, and or should be gone, or have to be gone. So that's the meaning which it gives, gantavyam gamaniyam. And similarly likhati, लेखितव्यं लेखनीयम्. अनन्तरं पठति पठितव्यं पठनीयम्. अनन्तरं वदति वक्तव्यं वदनीयं. स्मरति स्मर्तव्यं स्मरणीयं. पश्यति द्रष्टव्यं दर्शनीयं. पाठयति पाठितव्यं पाठनीयं. खादति खादितव्यं खादनीयम्. एवं एतेषां रूपाणि भवन्ति. अत्र तव्यत् अनीयर् एतयोः अर्थभेदः कोऽपि नास्ति. प्रथमं. द्वितीयः विषयः, एतादृशरूपाणि तव्यत् अनीयर् रूपाणि सर्वेषां धातूनां सर्वेषां क्रियापदानाम् अपि भवति. So these forms, tavyat aniyar forms, are there for all the verbs. So but they can be interchangeably used. Okay, so let us see and let us try to understand the usage of these words in a sentence. Like example, karyam kartavyam, karyam karaniyam. The work has to be done or work has to be done, same meaning. Karyam karaniyam, karyam kartavyam, both means the same. The work has to be done. And here one more thing to understand here is the kartavyam, karaniyam, gantavyam, gamaniyam. So all these forms, they are the visheshana forms. That means they undergo the changes according to the subject. So like as I said earlier, it undergoes it changes its form according to three factors. One is the vachanam, lingam, and vibhakti rupam. So when we use these sentences with any when we use these words with any sentences, let us assure that whether these three factors are matching. So here karyam kartavyam, karyam is napumsakalingam, kartavyam is napumsakalingam. And similarly karyam karaniyam, karyam is napumsakalingam, karaniyam is napumsakalingam.
तथैव श्लोकः पुल्लिङ्गशब्दः श्लोकः वक्तव्यः श्लोकः वक्तव्यम् if it is used like this it is a wrong usage so श्लोकः वक्तव्यः श्लोकः वदनीयः अनन्तरं विद्यालयः विद्यालयः पुल्लिङ्गशब्दः एकवचनरूपं प्रथमाविभक्तिरूपम् अतः विद्यालयः गन्तव्यः विद्यालयः गमनीयः एवमेव भवति उदाहरणं विद्यालयं गन्तव्यम् इति अशुद्धरूपं so श्लोकः वक्तव्यः the shloka has to be said and vidyalaya gantavyaha I have to there is no equivalent meaning in English needs to go to school and pariksha lekitavya pariksha strilinga roopam lekitavya iti bhavati pariksha lekitavya pariksha lekhaniya evam roopani bhavanti atrapi कर्तव्यं त्रीणि रूपाणि सन्ति कर्तव्यः कर्तव्या कर्तव्यं वक्तव्यः वक्तव्या वक्तव्यं गन्तव्यः गन्तव्या गन्तव्यं लेखितव्यः लेखितव्या लेखितव्यम् एवं त्रीणि रूपाणि प्रत्येकस्य पदस्य अपि भवन्ति अतः वयं सर्वदा वयं स्मरामः सर्वदा तव्यत् अनीय प्रयोगः लिङ्ग वचन विभक्ति भेदम् अनुसरन्ति तद् वयं सम्यक् वयं स्मरामः सो एतावत् पर्यन्तं कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति तथैव यदि शक्यते वयम् उदाहरणानि अपि वयं वदामः अस्तु अनन्तरं एतेषां तव्यत् अनीयर् एतयोः रूपाणि सर्वेषां क्रियापदानां भवन्ति इति वयं दृष्टवन्तः अतः वयम् अस्माकं समीपे एका आवलिः अस्ति क्रियापदरूपाणि अत्रापि अन्तिमपङ्क्तौ एतेषां रूपाणां अत्र तव्यत् अनीयर् इति पङ्क्तिः अस्ति अस्यां पङ्क्तौ तानि रूपाणि सन्ति अत्र गन्तव्या गमनीया आगन्तव्या आगमनीय पठितव्या पठनीया पतितव्या पतनीय क्रीडितव्या क्रीडनीया सो एवं सर्वेषां धातूनां सर्वेषां क्रियापदानाम् अपि रूपाणि अत्र सन्ति यदि समयः लभ्यते भवन्तः एकवारम् अत्र पश्यन्तु अनन्तरं अग्रिमविषयः वयं कार्यं कर्तव्यम् इति वयं वदामः कार्यं कर्तव्यं सो द वर्क हैज टू बी डन सो इदानीं प्रश्नः भवति हू हैज टू डू द वर्क सो कार्यं कर्तव्यं द वर्क हैज टू बी डन सो हू हैज टू डू द वर्क सो व्हेन यू वांट टू से द पर्सन or the any object which is involved in that action or which is doing that action. So in that case, that object or the person should be in the Tritiya usage. It will be in the Tritiya Vibhakti Rupam. So we already knew the 7 Vibhakti forms Prathama, Dvitiya, Tritiya, Chaturthi, Panchami, Shashti, Saptami. So in these, when you want to say the person who is doing the action in case of Tavyat and Aniyar usage, the person or the object should be in the Tritiya form. Example, Balakaha is the Prathama Vibhakti form, Balakam Dvitiya Vibhakti form, Balakena is the Tritiya Vibhakti form. So we have to use Balakena when you want to say boy has to do something. So boy has to do the work. For example, boy has to do the work. In that case, Balakena Karyam Kartavyam. Anantaram बालकेन श्लोकः वक्तव्यः बालकेन विद्यालयः गन्तव्यः बालकेन परीक्षा लेखितव्या अत्र बालकेन एवं भवति तथैव देवः देवेन मार्गः मार्गेण विद्यालयः विद्यालयेन गणेशः गणेशेन शिवः शिवेन सो एवं सर्वेषां
पदानां रूपाणि तृतीयाविभक्तिप्रयोगे भवति। अनन्तरं स्त्रीलिङ्गे सीता इति भवति चेत् सीतया, बालिका बालिकया, अनन्तरं नदी नद्या, अत्र देवी देव्या, नर्तकी नर्तक्या एवं रूपाणि भवन्ति। उदाहरणं बालिका अस्ति, बालिकया कार्यं कर्तव्यं, बालिकया कार्यं करणीयं, बालिकया श्लोकः वक्तव्यः, बालिकया विद्यालयः गन्तव्यः, बालिकया परीक्षा लेखितव्या एवं रूपाणि भवन्ति। तथैव पुष्पं नपुंसकलिङ्गे अपि पुल्लिङ्गरूपमेव, नपुंसकलिङ्गपुल्लिङ्गरूपम् एतयोः भेदः नास्ति, द्वे रूपे अपि समाने एव भवति। पुष्पं पुष्पेण, मित्रं मित्रेण, सो मित्रेण कार्यं कर्तव्यं, मित्रेण श्लोकः वक्तव्यः, मित्रेण विद्यालयः गन्तव्यः, मित्रेण परीक्षा लेखितव्या एवं भवति। तथैव सः इति भवति चेत् सः कार्यं करोति, तेन कार्यं कर्तव्यं, सः श्लोकं वदति, तेन श्लोकः वक्तव्यः, सः विद्यालयं गच्छति, तेन विद्यालयः गन्तव्यः, सः परीक्षां लिखति, तेन परीक्षा लेखितव्या। तथैव सा कार्यं करोति, तया कार्यं कर्तव्यं, तया श्लोकः वक्तव्यः, तया विद्यालयः गन्तव्यः, तया परीक्षा लेखितव्या। तथैव तत् तेन कार्यं कर्तव्यं, तेन श्लोकः वक्तव्यः, तेन विद्यालयः गन्तव्यः, तेन परीक्षा लेखितव्या। एवं सर्वदा कर्तृवाचकपदस्य तृतीया प्रयोगः एव भवति। So whenever you wanted to say the action, the person who is doing the action, that person should be in the tritiya form, which is nothing but the instrumental case in English. So अत्र कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। So अद्यतनकक्ष्यायाः संक्षेपः तव्येत् अनियर् इति वयं दृष्टवन्तः। यदा वयम् आङ्ग्लभाषया मस्ट शुड इति वयं वदामः, तस्मिन् समये तव्येत् अनियर् इत्यस्य प्रयोगं कर्तुं शक्नुमः। उदाहरणं बालकेन कार्यं कर्तव्यं, बालकेन पाठः पठितव्यः, बालिकया गीतं गातव्यं। सो एवं प्रयोगं वयं दृष्टवन्तः। If you want to watch more videos like this, please click on the subscribe button below and subscribe to the channel Sanskrit.today. And if you like this video, please share with your friends and interested people and group. And if you have any questions on these video topics or any feedback on the sessions, please post it on the comment section and click on the like button if you like this video. Thanks for watching online. धन्यवादः। वयम् अग्रिमकक्षायां वयं मेलिष्यामः। धन्यवादः।